स्वागतम्। इदानीं शुद्धिकौमुदी कक्षायाः आरम्भं कुर्मः। पूर्वतनकक्षायां यद् अस्माभिः किञ्चित् पठितमासीत् तस्य पुनः स्मरणं कृत्वा अग्रे गच्छामः। पूर्वतनकक्षायां ये विषयाः पाठिताः तेषां विषये सन्देहाः सन्ति चेत् आरम्भे प्रष्टुम् अर्हन्ति। आरम्भे मङ्गलं कुर्मः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। पूर्वतनकक्षायां ये विषयाः पाठिताः तेषां विषये सन्देहाः सन्ति चेत् हस्तम् उत्तोलयन्तु, एकैकशः पश्यामः। मंजुनाथ महोदय किमपि प्रष्टुम् इच्छति इति भाति। मंजुनाथ महोदय। वेंकटरामन महोदय। अतः प्रश्नं नास्ति महोदय। अस्तु। मंजुनाथ महोदय, भवता स्वयं म्यूट इति कृतमस्ति, तत् निष्कास्य भवान् प्रश्नं प्रष्टुम् अर्हति। सुमित्रा महोदय प्रश्नं पृच्छतु। नमस्ते महोदय। नमस्कारः। स्वरे परे मकारः आगच्छति इति उक्तवान्, अनन्तरं व्यञ्जने परे अनुस्वारः आगच्छति इति उक्तवान् खलु? अनुस्वारः लेखनीयः इति। अनुस्वारः मकारः इति तावदेव, लेखनं कथं करणीयम् इति एषः लेखनदोषः। अर्धमकारः इति नूतनः वर्णः नास्ति, अनुस्वारः एव। अनुस्वाररूपेण एकं डाट् इति वदामः खलु आङ्ग्लभाषया, तथा लेखनीयं वा अथवा म इति लेखनीयं वा इति लेखनविषये सः विचारः आसीत्। महोदय, मम क्लेशः अस्ति, अवसाने आगच्छति चेत् कथं लेखनं करोति? यदि अवसाने भवति तर्हि अर्धमकारः म इत्येव लेखनीयम्। मकारः एव लेखनीयम्। म इति रामम् इति म एव लेखनीयम्। अस्तु महोदय, धन्यवादः। तदेव मम क्लेशः। अग्रे गच्छामः। पुनस्मरणम् अत्र किञ्चित् पुनस्मारणं कुर्मः। लेखनदोषेषु वयं मकारलेखनम् इति विषये पश्यन्तः स्मः। अनुस्वारात् स्वरे परे मकारः एव लेखनीयः, न तु अनुस्वारः। अतः स्वरे परे मकारलेखनम् एव शुद्धम्, अनुस्वारलेखनम् अशुद्धम्। अनुस्वारविधायकं सूत्रं मोनुस्वारः इति। एतानि उदाहरणानि गतकक्षायां वयं दृष्टवन्तः। बालः गृहम् आगतवान् इत्यत्र म इति लेखनीयम्। रामः फलम् इच्छति इत्यत्रापि म इति लेखनीयं, यतः अग्रे स्वरः अस्ति। तथैव अग्रे रामं वन्दे इत्यत्र अग्रे व्यञ्जनवर्णः अस्ति, अतः अनुस्वारः लेखनीयः। गुरुं नमामि इत्यत्र न इति व्यञ्जनाक्षरमस्ति, अतः गुरुम् इति अनुस्वारः लेखनीयः। एषः कश्चन लेखनदोषः। एतावत्पर्यन्तं पूर्वतनकक्षायाम् अस्माभिः दृष्टम्। इदानीम् अग्रे गच्छामः। प्रायः वयं सर्वे एतानि पदानि जानीमः। अङ्गणम्, अण्डं, चञ्चूः,
शान्तः, पंपा इति एतानि पदानि सन्ति। अत्र वस्तुतः अङ्गणम्, अण्डं, चञ्चूः इति एतानि त्रीणि पदानि सन्ति। अत्र लेखनदोषः अस्ति। अङ्गणम् इति लेखनीयम्। तत् कथम् इति अग्रे पश्यामः। अनुस्वारस्य पुरतः वर्गीयव्यञ्जनानि य व ल वर्णाः यदा भवन्ति तदा तस्य सदृशः परसवर्णः आदेशः भवति। प्रायः भवन्तः सर्वे सन्धिः इति विषये सम्यक् जानन्ति एव। अत्र परसवर्णः भवति। पाणिनिसूत्रम् अनुस्वारस्य यै परसवर्णः इति। एतादृशेषु स्थलेषु परसवर्णरहितरूपाणि नाम अनुस्वारसहितानि परसवर्णरहितानि रूपाणि असाधूनि एव। यत्पूर्वं वयं दृष्टवन्तः अङ्गणम् एवम् अङ्गणम् इति लेखनम् अशुद्धम्, अण्डम् इति लेखनम् अशुद्धम्। तर्हि शुद्धं रूपं किम् अत्र पश्यामः। अङ्गणम् इति एवं लेखनीयम्। ङकारः, गकारस्य पूर्वं गकारः आसीत्, तस्य सवर्णः अन्तिमवर्णः ङकारः अङ्गणम् इति अत्र परसवर्णः अस्ति। चञ्चूः अत्रापि परसवर्णः अस्ति। अण्डम् इति अत्रापि परसवर्णः अस्ति। शान्तः इत्यत्रापि परसवर्णः अस्ति। पंपा इत्यत्रापि परसवर्णः। एवम् एतानि पञ्च शुद्धानि रूपाणि अङ्गणं, चञ्चूः, अण्डं, शान्तः, पंपा। अत्र सर्वत्र एतत् नित्यमेव भवति। एषः परसवर्णः नित्यं भवति। अङ्गणम् एवमेव लेखनीयम्, एवं न लेखनीयम्। अत्र यत् पूर्वं दर्शितम् अशुद्धानि इति एवं कदापि न लेखनीयम्। यतः अत्र सर्वत्रापि परसवर्णः नित्यः भवति। कुत्रचित् शब्देषु परसवर्णः विकल्पेन भवति। यथा संघटनं, संचयः। अत्र एतादृशेषु रूपद्वयमस्ति। संघटनम् इत्यपि लेखितुं शक्यते, संघटनं सम् इति लिखित्वा घटनम् इत्यपि लेखितुं शक्यते। अत्र सूत्रं वा पदान्तस्य। अत्र परसवर्णः एतादृशेषु स्थलेषु विकल्पेन भवति। कस्मिन् स्थले विकल्पेन? पदान्ते। यत्र पदस्य अन्तं भवति तत्र परसवर्णः विकल्पेन। संघटनम् इत्यत्र सम् इति पदम्, तथैव संचयः इत्यत्रापि सम् इति पदम्। अतः पदान्ते विद्यमानस्य परसवर्णः विकल्पेन भवति। अत्र गोविन्दराजमहोदयस्य प्रश्नः अस्ति, परसवर्णः नाम कः इति। परः नाम अग्रे विद्यमानः वर्णः। यथा अत्र प्रथमे यदि पश्यामः अम् गणम् इति अस्ति। अत्र ग इति अग्रे अस्ति कश्चन वर्णः। अम् इत्यस्य अग्रे ग इति व्यञ्जनाक्षरम् अस्ति। अग्रे इत्यस्य एव व्याकरणपरिभाषायां परवर्णः इति वदामः। परे अग्रे अस्ति इति। सवर्णः नाम तस्य सदृशः इत्यर्थः, अन्यस्य वर्णस्य सदृशः इति। गकारस्य सदृशः वर्णः अत्र ङकारः भवति। अङ्गणम् इति परसवर्णः आदेशः भवति। सन्धिः यदा अस्माभिः पठितः भवति
तत्र सन्धिविधायकसूत्रेषु एतत् मुख्यं सूत्रमस्ति अनुस्वारस्य ययि परसवर्णः इति पाणिनिसूत्रम्। परसवर्णः नाम अग्रिमवर्णस्य सदृशः वर्णः आदेशः यदा भवति तदा परसवर्णः इति वदामः। अत्र सर्वत्रापि अङ्गणम् इत्यत्र गकारस्य सदृशः ङकारः परसवर्णः आगतः। चञ्चूः इत्यत्र चकारस्य सदृशः ञकारः अन्तिमवर्णः आगतः। डकारस्य सदृशः णकारः आगतः। तकारस्य सदृशः नकारः, पकारस्य सदृशः मकारः इति परसवर्णः आदेशः जातः। परसवर्णः द्विविधः यदुक्तं पूर्वम्। अत्र सर्वत्रापि परसवर्णः नित्यः। अग्रे उक्तेषु उदाहरणेषु संघटनं संचयः इत्यत्र परसवर्णः विकल्पेन भवति इति एतावत्पर्यन्तं वयं परसवर्णः इति विषये दृष्टवन्तः। एकम् अभ्यासम् इदानीं कुर्मः। शुद्धं रूपं चिनुत। अत्र भवद्भिः वक्तव्यम् एतत् अत्र किं किं शुद्धम् अस्ति इति। एतानि पञ्चरूपाणि दत्तानि सन्ति। अत्र किं शुद्धं रूपम् अस्ति इति भवद्भिः वक्तव्यम्। श्रीधरमहोदयः हस्तम् उत्तोलितवान् अस्ति। श्रीधरमहोदय। नमस्ते महोदय। नमस्ते। प्रथमम् अङ्गणम् एकम् एव शुद्धं रूपं वक्तव्यम्। एकमेव शुद्धम् अण्डम् एव शुद्धम् एकम् अस्ति। अस्तु, धन्यवादः। एकक्षणम्। अत्र बहवः हस्तम् उत्तोलितवन्तः सन्ति। पूर्वतनकक्षायां ये सन्देहमेव न पृष्टवन्तः तान् पश्यामः। रामप्रिय महोदय। पंपा इति शुद्धं रूपम्। अस्तु, अत्र शुद्धं रूपं द्वयमेव अस्ति। अण्डम् इति पंपा इति द्वयमपि शुद्धं रूपम् अस्ति। अन्यद् त्रयमपि रूपम् अशुद्धम्। अग्रिमे अभ्यासे अन्येषाम् अवसरः लभ्यते। शुद्धानि रूपाणि अत्रैव सन्ति। अङ्गणं, चञ्चूः, अण्डं, शान्तः, पंपा इति एतानि पञ्च शुद्धानि रूपाणि। अग्रिमविषयं पश्यामः। द्वित्वम् इति कश्चन विषयः। केषाञ्चित् पदानां लेखनावसरे केचन वर्णाः द्विवारं लेखनीयाः। उच्चारणश्रवणे अस्माकं कदाचित् ज्ञानं न भवेत्, किन्तु लेखनावसरे तु अस्माभिः द्विवारं लेखनीयं भवति। एते सर्वे शब्दाः प्रायः अत्यन्तं प्रसिद्धाः एव, किन्तु वयं तेषां लेखनसमये बहुधा दोषं कुर्मः। अतः तस्य दोषस्य निवारणाय इदानीं द्वित्वम् इति विषयं पश्यामः। कानिचन उदाहरणानि पश्यामः। महत्त्वम् इति पदमस्ति। सर्वदा वयं प्रायः एवं लिखामः, महत्त्वम् इति। तत्र तकारस्य द्वित्वमस्ति, नाम द्विवारं लेखनीयः तकारः। तत्र पदविभागः महत् त्वम् इति पदविभागः। तथैव सत्त्वम्
सत् त्वम् इति पदविभागः। तत्त्वम् एतस्य पदस्य लेखनावसरे बहुधा अस्माभिः दोषः क्रियते। एकः एव तकारः एवं लिख्यते, तथा न लेखनीयं। तत्त्वम् इति तकारद्वयं लेखनीयं। सात्विकं, सात्विक आहारः इति वयं वदामः। सात्विकम् अत्रापि तकारः, तकारस्य द्वित्वं करणीयम्। उज्ज्वलः, उत्ज्वल अत्र सन्धिः भवति। उज्ज्वलः इत्यत्रापि द्वित्वं जकारस्य। पाश्चात्य शब्दविषये बहुधा अस्माकं दोषः भवत्येव लेखनावसरे। पश्चात् इति शब्दः, अस्मात् त्यक् इति प्रत्ययः। पाश्चात्यः तकारः द्विवारं लेखनीयः, तकारस्य द्वित्वं भवति। पाश्चात्यः इति द्वित्वविषये एतानि उदाहरणानि दृष्टवन्तः। इतोपि कानिचन उदाहरणानि पश्यामः। कार्तिकमासः, कार्तिक अत्र कृत्तिका इति शब्दः, अतः तत्र कार्तिकमासः इति तकारस्य द्वित्वं भवति। तकारः द्विवारं लेखनीयः। तज्ञः, अत्रापि वयं बहुधा दोषं कुर्मः। तज्ञः, तत् ज्ञः अत्रापि सन्धिः भवति। तत् ज्ञः, तज्ञः। कित्वं, कित् त्वं, कित्वं। छिद् त्वा, छित्त्वा तकारस्य द्वित्वं। भिद् त्वा, भित्त्वा। उद्ध्वस्तः, अत्र धकारद्वयमस्ति। उत् ध्वस्तः, उद्ध्वस्तः इति द्वित्वम् अत्र भवति। एषा काचित् सामान्या द्वित्वस्य प्रक्रिया। अत्र सर्वत्रापि अस्माकं लेखनदोषः भवति, तस्य दोषस्य निवारणं करणीयं। पुनरपि तानि उदाहरणानि स्मरामः। महत्त्वं, सत्त्वं, तत्त्वं, सात्विकं, उज्ज्वलः, पाश्चात्यः, कार्तिकमासः, तज्ञः, कित्वं, छित्त्वा, भित्त्वा, उद्ध्वस्तः इति एतानि द्वित्वस्य उदाहरणानि। यत्र अस्माभिः बहुधा दोषः क्रियते तानि कानिचन उदाहरणानि अत्र दृष्टानि। एतस्मिन् विषये कोऽपि सन्देहः नास्ति इति चिन्तयामि। यदि कस्यापि सन्देहः अस्ति ते हस्तम् उत्तोलयितुम् अर्हन्ति। द्वित्वम् इति विषये विशेष नियमः इति नास्ति, किन्तु एतानि पदानि एव स्वयं तथा सन्ति। तस्य सर्वत्रापि तकार यत्र यत्र वर्णः द्विवारं लेखनीयः तानि पदानि एव तथा लेखनीयानि सन्ति। तत्र नियमः इति विशेष नियमः नास्ति, तत् पदमेव तादृशम्, अतः अस्माभिः तथा लेखनीयम्। संक्षेपेण वयमिदानीं कांश्चन प्रश्नान् स्वीकुर्मः। प्रेमा महोदय, प्रेमा महोदय श्रूयते वा? श्रीधर महोदय? अस्तु महोदय। श्रीधर महोदयस्य प्रश्नः अस्ति वा? नास्ति महोदय। अस्तु। वेंकटरामन् महोदय? वेंकटरामन् महोदय प्रश्नमस्ति महोदय। पृच्छतु। किञ्चित् उद्ध्वस्तः
शब्दं किं वदामि? उद्ध्वस्तः कुत्रापि ध्वंसः भवति चेत् तत्र उद्ध्वस्तः इति प्रयोगः भवति। प्रोनौन्सियेशन् ऐ एम् आस्किङ्ग्। उद्ध्वस्तः वा? उद्ध्वस्तः धकार महाप्राणः, धकार महाप्राणः, एकः अल्पप्राणः द, एकः महाप्राणः मिलित्वा उद्ध्वस्तः इति। धन्यवादः। मीना महोदय, हेलो, प्रश्नः अस्ति वा? हरि ओम्। हरि ओम्, श्रूयते वा? श्रूयते, पृच्छतु। कोऽपि प्रश्नः अस्ति? इदानीं प्रीवियस् तिङ्ग् प्रश्नः इरुन्दது कक्षायाः अन्ते स्वीकुर्मः, हस्तम् अन्ते पश्यामः। ओके। वरदन् महोदय, पूर्वपाठं परसवर्णः is it the pa varga, all pa vargas, the anuswara is not required, or परसवर्णः इत्युक्ते अग्रिमवर्णस्य सदृशः वर्णः। प्रायः भवान् सन्धि विषये यदि पठितवान् अस्ति तत्र कः वर्णः कस्य सवर्णः इति विषयः उक्तः भवति। तत्र उदाहरणम् इदानीम् अम् इत्यस्य सवर्णः एषः अनुनासिकः, अतः ङ इति अनुनासिकः वर्णः इति सावर्ण्यं तत्र उक्तं भवति सन्धि पाठसमये। अत्रापि ते वर्णाः स्वीकरणीयाः। but ga is not pa varga, no? Anganam, ga is that comes ka varga, no? Not pa varga. Parasavarna is परसवर्ण इत्युक्ते अग्रिमवर्णः यः कोऽपि भवति। अत्र पश्यतु, अग्रे च अस्ति, त अस्ति, ड अस्ति, प, यत्किमपि अग्रिमवर्णस्य सवर्णः प्रायः अन्तिमवर्णः भवति। ग इत्यस्य अन्तिमवर्णः ङ, अत्र स्पष्टं भवति। ग इत्यस्य अन्तिमवर्णः ङ, कवर्गस्य अन्तिमः ङ, चवर्गस्य अन्तिमः ञ, टवर्गस्य अन्तिमः ण, तवर्गस्य अन्तिमः न, पवर्गस्य म, एवं परसवर्णः भवति। उत्तरं स्पष्टमस्ति वा? I'm still, so pa parasavarnaka includes all ka, cha, ta, pa, ta, everything. यत्किमपि अग्रिमवर्णः, पुरतः यः वर्णः भवति, नेक्स्ट् लेटर् यत् अग्रिमवर्णः भवति खलु, तस्य सवर्णः भवेत्, तावानेव नियमः। सवर्णः कः भवति? तत्र तस्य वर्गस्य अन्तिमवर्णः प्रायः सवर्णः भवति। तत्र अन्येपि विचाराः सन्ति। भवान् सन्धिपाठे यदि परसवर्णसन्धिः इति पठितवान् अस्ति तदेकवारं पुनः स्मरणं करोतु। बालकृष्णन् महोदय, उद्ध्वस्य पदस्य किञ्चित् स्पष्टं करणीयमिति प्रार्थयामि। उद्ध्वस्तः इति अस्ति, तत्र द्वित्वं भवति इति विषयः, तावदेव। ध्वस्तः अर्थः किम्? ध्वंसः, ध्वंसः इत्येव अर्थः। ध्वस्तः इत्यस्य ध्वंसः अभवत्, धन्यवादः। सम्यक् ध्वंसः अभवत् इत्यर्थः। प्रेमा महोदय, गोविंदराज महोदय, गोविंदराज महोदयः स्वयं निःशब्दं कृतवान् अस्ति। यदि प्रश्नः अस्ति प्रष्टुं शक्नोति।
वृन्दा महोदय। हलो नमस्ते। नमस्ते। तत्र विवरणे अनुस्वारस्य पुरतः वर्गीयव्यञ्जनानि यवलाश्च यदा भवति तदा सादृशः परसवर्णः लेखनीयः इत्यासीत्। यवलाश्च तस्य उदाहरणानि अस्ति? तस्य उदाहरणानि अग्रिमकक्षायाम् अहं पुनः दर्शयामि। अत्र केवलं वर्गीयव्यञ्जनानि स्वीकृतानि सन्ति। अस्तु। शारदा महोदय। प्रायः सर्वेषां प्रश्नाः उत्तरिताः इति चिन्तयामि। अग्रे गच्छामः। पाश्चात्यः इत्यस्य पदस्य अर्थः वयं सर्वे जानीमः। हरि ओम्। हरि ओम्। श्रूयते वा? श्रूयते, पृच्छतु। हरि ओम् महोदय। शारदा। नमस्कारः, वदतु। तज्ञः हरि ओम् इति पदमस्ति किल? अस्ति। तत्ज्ञः नकारस्य स्थाने जकारः आगच्छति। सत्यं। द्वित्वं कुत्र अस्ति? तत्र जकारः एव जकारः अस्ति खलु तत्र। अत्र एषा सन्धिः इति न चिन्तनीयं। तत्र जकारः द्विवारमस्ति खलु। जकारः द्विवारमस्ति, तदेव द्वित्वं तत्र। अत्र सन्धिविषये चर्चा न प्रचलति इदानीं। तज्ञः इति पदे जकारः द्विवारमस्ति इति विषयः, तावदेव। सन्धिः इति विषयः अत्र नास्ति। श्रेया महोदयायाः प्रश्नः अस्ति, पाश्चात्यः इत्यस्य अर्थः कः इति। विदेशीयाः ये भवन्ति, भारतं पूर्वस्मिन् प्रदेशे अस्ति, पूर्वदेशे अस्ति, अस्माकं देशात् तस्मिन् पार्श्वे ये भवन्ति ते पश्चात् विद्यमानाः, ते पाश्चात्याः। विदेशीयाः इति अर्थे तस्य पदस्य प्रयोगः अस्ति। कल्पिता महोदयायाः प्रश्नः अस्ति, कार्तिकमासः इति पदे कथं तत्र तकारद्वयमिति। तत्र पदमेव कृत्तिका इति पदं। कृत्तिका इति पदे एव तकारद्वयमस्ति, अतः कार्तिकमासः इत्यत्रापि तकारः द्विवारं श्रूयते। अन्यान् प्रश्नान् पुनः अग्रे स्वीकुर्मः। अरुण महोदयस्य कोऽपि प्रश्नः अस्ति वा? I have a, I'm sorry, I can't speak in Sanskrit. In Satvikam, what is the Vigraha Vakya? तद् विग्रहवाक्यम् अहं सद्यः एव इदानीं वदामि अग्रे। श्रीनिश्चल महोदय। नमो नमः। नमो नमः। अत्र छिद् इति धातु अस्ति, तद् त्वा इति अस्ति। तर्हि धातूनां कृते एव एतत् भवति वा, नो चेत् सन्धि इति भवान् उक्तवान्, किञ्चित् स्पष्टं करणीयं। तथा किमपि नास्ति। अत्र द्वित्वम् अस्ति इत्येव विषयः। चित्वा इत्यत्र तकारः द्विवारं लेखनीयः इति विषयः अत्र अस्ति।
अत्र सन्धिः इति विषये चर्चा न प्रचलति। तकारः द्विवारं लेखनीयः। कानि उदाहरणानि इत्युक्ते छित्त्वा भित्त्वा कित्वम् इत्यादि उदाहरणानि इति। अत्र सन्धिः भवति इति सः अन्यः विचारः। अत्र सर्वत्रापि धातु विषयं धातु कृते एव भवति वा नो चेत् तत्र द्वित्वा तथा किमपि नास्ति। यथा उपरि तज्ञः इति अस्ति, तज्ञः तत्र धातुः नास्ति, तत्र नास्ति, तदेव तथा धातुः विषये एतद् नास्ति। यत्र अस्माभिः तकारद्वयं लेखनीयम् इति एतानि कानिचन उदाहरणानि सन्ति। अस्तु, अग्रे गच्छामः। द्वित्वम् इति विषये वयम् इदानीं दृष्टवन्तः। अग्रे पश्यामः। द्वित्वस्य एव अन्यानि उदाहरणानि। येषां पदानाम् अन्तिमस्वरात् पूर्वं द्वित्वघटितवर्णौ भवतः तेषां तृतीया विभक्तौ द्वित्वं स्यादेव। यथा वृत्तिः। वृत्तिः इत्यस्मिन् पदे अन्तिमः स्वरः इकारः। इकारात् पूर्वं द्वित्वघटितवर्णौ स्तः। कौतौ वर्णौ तकारः। तकारद्वयमस्ति। एतादृशानि यदा उदाहरणानि भवन्ति तेषां तृतीयादिविभक्तौ, तृतीया षष्ठी इत्यादि विभक्तौ द्वित्वम् अवश्यं भवति। वृत्तिः इत्यस्य तृतीया विभक्तौ वृत्त्या इति। तथैव भित्तिः इत्यत्र तस्य तृतीया विभक्तौ भित्त्या। अन्यानि कानिचन उदाहरणानि पश्यामः। प्रवृत्तिः इति प्रथमा विभक्त्यन्तं पदं, प्रथमान्तं पदं प्रवृत्त्या इति तकारद्वयं लेखनीयं। विच्छित्तिः इति पदं, तस्यापि तकार तृतीया विभक्तौ तकारद्वयं लेखनीयं। विपत्तिः इत्यत्रापि विपत्त्या तकारद्वयं लेखनीयं। बुद्धिः बुद्ध्या इति लेखनीयं। शुद्धिः शुद्ध्या। व्युत्पत्तिः व्युत्पत्त्या। पूर्वतन विषयस्य विषये हस्तम् उन्नीतवन्तः सर्वे एकवारं हस्तम् अधः कुर्वन्तु, नो चेत् पुनः यदा अग्रे सन्देहः भवति कस्य इति न ज्ञायते। एतत् एपि अत्र प्रवृत्त्या, विच्छित्त्या, विपत्त्या, बुद्ध्या, शुद्ध्या, व्युत्पत्त्या इत्यत्रापि द्वित्वं करणीयम् इति एषः नियमः। अन्यानि उदाहरणानि पश्यामः। एतानि उदाहरणानि अन्तिमस्वरात् पूर्वं यदा द्वित्वघटितवर्णौ भवतः तदा तृतीयादिषु विभक्तिषु द्वित्वम् अवश्यं करणीयम् इति। अन्यः कश्चन नियमः अस्ति द्वित्वस्य विषये। द्वित्वघटितेन उपान्त्यवर्णेन युक्ताः शब्दाः ये सन्ति तेषां यदा सन्धिः भवति तदा अपि द्वित्वं करणीयम् इति नियमः। अत्र पश्यामः उदाहरणानि। शुद्ध्यर्थम्। शुद्ध्यर्थम् इति एवं लेखनं। दकारः एकः एव लिखितः, एतत् अशुद्धं। समृद्ध्यर्थकः। अत्रापि धकारः एकः एव। प्रवृत्त्यादयः। तकारः द्विवारं लेखनीयः। समृद्ध्युपायः। दकारः धकारश्च। उत्पत्त्यर्थे तकारः द्विवारं लेखनीयः। एतानि शुद्धानि रूपाणि।
यत्र उपान्त्यवर्णेन युक्ताः शब्दाः, अत्र शुद्ध्यर्थम् इत्यत्र शुद्धि अर्थम् इति संधिः भवति, तादृशे स्थले अत्र सर्वत्रापि द्वित्वं करणीयम् इति अत्र बहु विशेषविचारः कोऽपि नास्ति। अग्रे गच्छामः। प्रायः एतानि प्रसिद्धानि पदानि सन्ति, तत्र सर्वत्र अस्माभिः बहुधा दोषः क्रियते। दुस्थितिः, मनस्थितिः, निस्पृहः इत्यादिषु। अतः तेषां विषये अस्माभिः विशेष अवधानं दातव्यं। सः विषयः अत्र स्वीकृतः। केषुचित् पदेषु दुस् दुर् इत्यादीनां प्रादीनाम् उपसर्गाणाम् अनन्तरं सकारादिः शब्दः भवति, नाम शब्दस्य आरम्भे सकारः भवति। तत्र विसर्गसन्धिः करणीयः। सः विसर्गसन्धिनियमः अस्माभिः स्मरणीयः। विसर्गः लेखनीयः अथवा सकारः लेखनीयः। कानिचन उदाहरणानि पश्यामः। सकारः यदि लिख्यते सकारद्वयं दृश्यते, अथवा तत्र विसर्गः लिख्यते चेत् एकः विसर्गः एकः सकारः। दुस्स्थितिः एवं लेखनम् अशुद्धम्। दुस् स्थितिः अत्र सकारद्वयमस्ति, शुद्धं रूपम्। अथवा यदि विसर्गसन्धिः क्रियते अत्र दुस्स्थितिः, यदि सन्धिः न क्रियते तदा दुस्स्थितिः। सन्धिनियमः अस्माभिः अत्र स्मरणीयः। मनस्थितिः, मनस् स्थितिः, मनस्थितिः। मनः अत्र यदि विसर्गः लिख्यते एवं लेखनीयं, विसर्गः न लिख्यते यदि एवं लेखनीयम्। एवं लेखनम् अशुद्धम्। निस्थानं, निस्पृहः, शिरस्नानं, वयस्तरः। अन्यानि उदाहरणानि। वक्षस्थलं, निस्सृतं, निस्वार्थः, अप्सरस्त्री, ज्योतिषशास्त्रं, दुःस्वप्नः। एवं लेखनम्। एकैकः वर्णः अत्र सर्वत्र लिखितः, तत् एतत् सर्वम् अशुद्धमेव। सकारद्वयं लेखनीयम् अथवा विसर्गः, सकारद्वयम् अथवा विसर्गः, सकारद्वयम् अथवा विसर्गः। एषः नियमः दुस् दुर् इति एतादृशानाम् उपसर्गाणां विषये एव भवति। एषः अपि द्वित्वस्य नियमः। अन्यदेकं प्रसिद्धं पदमस्ति, वयं सर्वदा प्रयोगं कुर्मः, दत्त्वा इति। तत्र दत्त्वा इति द्वित्वम् अवश्यं लेखनीयम्। अस्माभिः बहुधा द्वित्वं न लिख्यते एव। दत्त्वा इति लेखनीयम्। तत्र प्रक्रिया अत्र विवृता अस्ति। दा धातोः त्वा प्रत्यये दत् इति आदेशः भवति, धत् इति आदेशः भवति, तदा दत्त्वा इति रूपं भवति। समाननियमः इत्यस्य पाणिनिसूत्रं किमपि नास्ति, एवं लेखनप्रक्रिया इत्येव। ते शब्दाः एव तथा सन्ति। तत्र सामान्यनियमः तृतीयः इत्यत्र तु सन्धिः भवति इति अस्माभिः स्मरणीयम्। एतावत्पर्यन्तं ये विषयाः उक्ताः, तेषां विषये कोऽपि सन्देहः अस्ति चेत् हस्तम् उत्तोलयितुम् अर्हन्ति। यदि सन्देहः नास्ति किञ्चित् अग्रे गच्छामः। द्वित्वं कुत्रचित् विकल्पेन भवति, यथा मर्यादा। अत्र द्वित्वं विकल्पेन भवति। यकारः, यकारस्य द्वित्वं कदाचित् भवति, कदाचित् न भवति। उभयथापि
लेखितुं शक्यते। अर्कः अर्कः ककारस्य द्वित्वं क्रियते न क्रियते एवमपि लेखितुं शक्यते। तात्पर्यं तात्पर्यं न ह्यस्ति अत्र यकारस्य द्वित्वमस्ति। अपह्नुतिः हकारस्य द्वित्वमस्ति। सिद्ध्यति अत्रापि द्वित्वमस्ति। शुद्ध्युपास्यः अत्र कश्चन दोषः दृश्यते। धकारः द्विवारं लेखनीयः आसीत्। अत्र सर्वत्रापि उदाहरणेषु द्वित्वं विकल्पेन भवति। सूत्रद्वयमस्ति अत्र अचो रहाभ्यां द्वे इति अनचि च इति। एताभ्यां सूत्राभ्याम् अत्र द्वित्वं विकल्पेन भवति। उभयतापि लेखने कोऽपि दोषः तु नास्ति। प्रसिद्धम् अन्यत् पदमस्ति, वयं सर्वे जानीमः, सन्यासी इति। सन्यासी इत्यत्र यदि वयम् अनुस्वाररहितं रूपं लिखामः तत् अशुद्धं। संन्यासी इति एवं शुद्धं रूपं लेखनीयं, यतः अत्र सम् इति उपसर्गः, अतः अनुस्वारः लेखनीयः एव। अत्र बहुधा अस्माभिः अनुस्वारः त्यज्यते, अनुस्वारः न त्यक्तव्यः। सन्यासी संन्यासी इति एवं अनुस्वारसहितं रूपम् अस्माभिः लेखनीयम्। पूर्वतनकक्ष्याविषये केऽपि प्रश्नाः सन्ति इति उक्तमासीत् पूर्वं। ते प्रश्नाः इदानीं प्रष्टुं शक्याः। कृपया हस्तम् उत्तोलयन्तु। पूर्वतनकक्षाविषये प्रश्नाः सन्ति इति उक्तमासीत्। तादृशाः कृपया हस्तम् उत्तोलयन्तु। तान् प्रश्नान् इदानीं स्वीकुर्मः। पूर्वतनकक्षाविषये कस्य प्रश्नः आसीत्? श्रीनिश्चला महोदय, हरि ओम्। हरि ओम्। पूर्वतनकक्षाविषये प्रश्नः अस्ति वा? नैव, तद्वित्वस्य विषये एव अहं पृष्टवती। पृच्छतु। कथं जानीमः कुत्र द्वित्वं भवति कुत्र न भवति इति? तत्र पुनः पुनः अभ्यासः एव करणीयः। पदानि पुनः पुनः ज्ञात्वा प्रयोक्तव्यानि लेखनीयानि च। अस्तु महोदय। वेङ्कटरामन् महोदय। प्रश्नः नास्ति महोदय। अकल्पिता महोदय। अकल्पिता महोदय, प्रश्नः अस्ति? हरि ओम्। हरि ओम्, वदतु। साहाय्यम् इति पदे यकारस्य द्वित्वं भवति वा? द्वित्वं भवति। द्वित्वं भवति। भवति। यकारस्य द्वित्वं भवति। साहाय्यम् इत्यत्र। अस्तु। सडगोपन् महोदय। सडगोपन् महोदयस्य ध्वनिः। अनुस्वारः इति अत्र उपसर्गगतः मकारः लोपं नार्हति कथमपि, अतः अनुस्वारः लेखनीयः इत्यत्र अनुस्वारस्य ययि परसवर्णः इत्यपि भवति वा न वा? अनुस्वारस्य ययि परसवर्णः न भवति तत्र। यतः अग्रे नकारः अस्ति, सः समानः एव वर्णः, तस्य अन्यः सवर्णः वर्णः इति न भवति। परसवर्णः इति कश्चन सन्धिः,
सः सन्धिः अत्र न भवति। नकारः तु ए लेटर् एव, तथापि परसवर्णसन्धिः न भवति वा? परसवर्णसन्धिः अत्र न भवति। नमस्ते, थैंक यू। मूर्ति महोदय, मूर्ति महोदयस्य ध्वनिः न श्रूयते। परसवर्णीय विषये द्वितीयसूत्र विषये किञ्चित् स्पष्टीकरणं। तत्र सूत्राणि विशेषेण तथा न उच्यन्ते अस्यां कक्षायां, सूत्रमेव तत्र स्वीक्रियते सामान्यतः। अचोरहाभ्यां द्वे इति प्रथमं सूत्रम्। अच् इत्युक्ते स्वरवर्णः, तस्मात् परः रेफः हकारः, तकारः हकारः यदा भवति तदा तेषां द्वित्वं भवति इति प्रथमसूत्रस्य अर्थः। अचः पराभ्यां रेफः हकाराभ्यां परस्य यरः द्वे वास्तः इति सूत्रम्। अचोरहाभ्यां द्वे इति। यदि एषः नियमः यः उक्तः तस्मात् परः यदि स्वरः भवति तदा एतादृशं द्वित्वं न भवति इति द्वितीयं सूत्रं वदति। सूत्रार्थः श्रुतः इति चिन्तयामि। धन्यवादः। प्रायः सर्वेषां सन्देहाः परिहृताः इति अहं चिन्तयामि। संस्कृतम् इति शब्दस्य शुद्धं रूपम् इत्यस्य प्रश्नस्य अर्थः न अवगतः। सन्यासी इत्यत्र सम्यक् न्यासी सन्यासी इत्येव विग्रहवाक्य, अत्र समासः नास्ति, अतः विग्रहवाक्यम् इति न भवति अत्र। सन्यासी इत्यत्र सम् इति उपसर्गः, न्यासी इति पदं, सन्यासी इति। अन्तिमम् एकम् उदाहरणं स्वीकुर्मः। एतेन उदाहरणेन कक्षाम् अद्य समापयामः। प्रसिद्धं पदमस्ति पुल्लिङ्गः इति। तत्र सर्वत्रापि अस्माभिः बहुधा दोषः क्रियते। सः कथं लेखनीयः इति अत्र पुस्तकस्थमेव चित्रं मया स्वीकृतमस्ति। पुंलिङ्गः इति स्थिते वा पदान्तस्य इति सूत्रेण विकल्पेन परसवर्णः। परसवर्णे कृते लकारस्य सवर्णः न इति आदेशः। तदा पुल्लिङ्गः अनुनासिक घटित लकारः। अत्र लकारद्वयं भवति। परसवर्णः विकल्पेन इति उपरि सूत्रेण उक्तं। तदा यदा परसवर्णः न भवति तदा अनुस्वारः भवति। पुंलिङ्गः इति रूपम्। एवं यत्र द्विधा लेखितुं शक्यते पुल्लिङ्गः इति पदम्। एकं तु परसवर्णसहितं रूपं पुल्लिङ्गः इति। अत्र अनुनासिकः अस्ति, लकारद्वयमस्ति। यदा परसवर्णः न भवति पुंलिङ्गः इति द्विधा लेखनं शक्यते। एवं लेखनम् अशुद्धम्। एतद्वयमपि अशुद्धम्, एतद्वयं शुद्धम्। लकारद्वयं लिखितं चेत् अनुनासिकमेव लेखनीयम्। एषः नियमः। लकारद्वयमस्ति, अनुनासिकः अस्ति। अनुस्वारः लिखितः चेत् एकः एव लकारः लेखनीयः। अन्यानि सर्वाणि रूपाणि अशुद्धानि एव। अत्र
अवधातव्यः अन्योपि विषयः। वस्तुतः अत्र परसवर्णः लकारस्य भवति, नाम एवं लेखनीयं। वस्तुतः लकारस्य खलु परसवर्णः भवति, किन्तु संस्कृतलिपिः देवनागरी लिपिः तथा अस्ति इत्यतः पु इत्यस्य उपरि अनुनासिकः लिख्यते। अत्र लिपिः एव कारणं, किन्तु उच्चारणं तु पुल्लिङ्गः इत्येव उच्चारणीयम् अस्माभिः इति प्रथमः अध्यायः। एतावता अस्माभिः प्रथमाध्यायस्य विषयाः चिन्तिताः। लेखनदोषाः इति प्रथमः अध्यायः अत्र समाप्तः। अद्य उक्तेषु अंशेषु अथवा पूर्वतनकक्षायाम् उक्तेषु अंशेषु केऽपि प्रश्नाः सन्ति चेत् प्रष्टुम् अर्हन्ति। महादेवन् महोदय। नमस्ते। नमस्ते। पुल्लिङ्गः इति शब्दे अनुनासिकलकारः प्रथमलकारः वा द्वितीयलकारः? तत्र अनुनासिकः लकारः एकः एव, तस्य परसवर्णः द्वितीयः लकारः भवति। अस्तु। श्रीनिश्चला महोदय, प्रश्नाः सन्ति वा? नैव महोदय। पूर्वतन उदाहरणानां विषये प्रश्नः अस्ति हरिप्रिया महोदयायाः। उध्वस्थः इत्यत्र द्वित्वम् अस्ति, तत्र दकारस्य द्वित्वं जातं, दकारः द्विवारं जातः, तत्र एकस्य पुनः सन्धिः भवति, तदा उध्वस्थः इति रूपं भवति। मीना महोदया, प्रश्नः अस्ति वा? PDF नोट्स् प्रेषितव्यं वा? तथा किमपि नास्ति। यदि भवन्तः प्रेषयितुम् इच्छन्ति तर्हि प्रेषयितुं शक्नुवन्ति। श्रीपाद अय्यङ्गार महोदय, प्रश्नः अस्ति वा? अन्येषां केषामपि प्रश्नः नास्ति इति चिन्तयामि। महादेवन् महोदय, प्रश्नाः सन्ति वा? नास्ति महोदय। सर्वेभ्यः धन्यवादाः। शुभरात्रिः।